ఓం శ్రీ మహాగణాధిపతయ నమ ఓం మహా సరస్వతమల్కమ్ టు లాన్ యర్స్ లైఫ్ స్టైల్ ఫ్రెండ్స్ ఈరోజు ఒక మంచి అష్టలక్ష్మి స్తోత్రం చక్కగా పాడి వినిపించబోతున్నాను సుందరి మాధవి చంద్ర సహోదరి హేమమయే మమే ముగ मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि दिवसु पूजितं सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय माम् ऐकलिकल्मष नासिनी कामिनी वैदिकरूपिणी वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मंगलदायिनी अम्बुजवासिनि पादयुगे। जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय मां जय वरवर्णिनि वैष्णवी भागवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित ज्ञानविकासिनी शास्त्रनुते भवभयहारिणि पापविमोचिनि पादयुते जय जय हे कामिनी धैर्यलक्ष्मी सदा पालय मा जय जय दुर्गति कामिनी सर्वफल सर्वफलप्रदा शास्त्रमये रधगजतुर्ग पदादिसमावृत परिजनमण्डित लोकनुते हरिहर ब्रह्मसु सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मि सदा पालय मा ऐखगवाहिनि मोहिनिचक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते मनुजसुरासुर मानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सदा पालय मा जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्जित कुङ्कुमधुसरभूषितवासितवाद्यनुते वैभववन्दित शङ्करदेशिक मान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मी सदा पालय मां प्रणतसुरेश्वरी भारती भार्गवी सोक रत्नमये मणिमयभूषित रतमये मणिमयभूषितकर्णविभूषण हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे कामिनी विद्यालक्ष्मि सदा पालय मां धीमि धीमिं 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 धीमि दुन्दुभिनादसुपूर्णमये घुमघुमघुं घुम घुं गुम गुं घुमा शङ्खनिनादसुवाद्यनुते गुम गुम हाससु पूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मि సదా పాలయమా అష్టలక్ష్మి స్తోత్రం సంపూర్ణం శ్రీ లక్ష్మీనారాయణ అర్పణమస్తు ఇక ఈ వీడియో అయితే ముగించేస్తున్నాను మరో మంచి వీడియోతో తప్పకుండా కలుస్తాను కీప్ ఆన్ వాచింగ్ లావనియా స్లాస్టైల్